चतुस्सप्ततितमः सर्गः। ओषधिपर्वतानयनं तयोस्तदा साधितयोरणाग्रे मुमोहसैन्यं हरिपुङ्गवानां सुग्रीवनीलाङ्गदजाम्बवन्तो न चापि किञ्चित् प्रतिपेदिरेते। ततो विषण्णं समवेक्ष्य सैन्यं विभीषणो बुद्धिमतामरिट्टः उवाच शाखा मृगराजवीरानाश्वासयन्न प्रतिमैर्वचोभिः मा भेषणास्त्यत्र विषादकालो यदार्यपुत्रौ ह्यवशौ विषण्णौ स्वयंभुव वाक्यमथोद्वहन्तौ यत्सादिताविन्द्रजिदस्तरजालैः तस्मै तु दत्तं परमास्त्रमेतत् स्वयंभुवा ब्राह्ममखोगमेकं तन्मानयन्तौ रुधिराजपुत्रौ निपातितौ कोऽत्र विषादकालः ब्राह्ममस्त्रं ततो धीमान् मानयित्वात् मारुतिः विभीषणवच श्रुत्वा हनुमांस्तमथाब्रवीत् एतस्मिन् निहते सैन्ये वानराणां तरस्विनां यो यो धारयते प्राणांस्तं तमाश्वासयावहै तावुभौ युगपद्वीरौ हनुमद्राक्षसोत्तमौ उल्काहस्तौ तदा रात्रौ रणशीर्षे विचेरतुः भिन्नलाङ्गूलहस्तोर्पादाङ्गुलिशिरोधरैः सर्वद्भिः क्षतजं गात्रैः प्रसवद्भिस्ततस्ततः पतितैः पर्वताकारैर्वानरैरभिसङ्कुलाम् शस्त्रैश्च पतितैर्द्वीपैर्ददृशा ते वसुन्धरां सुग्रीवमङ्गलं नीलं शरभं गन्धमादनं गवाक्षं च सुषेणं च वेगदर्शिनामाहुतं मैन्दं नलं ज्योतिमुखं द्विविधं पनसन्तथा एतश्चान्यांस्ततो वीरौ ददृशा ते हतान्रणे सप्तश्रीहता कोट्या वानराणां तरस्विनामन्नः पञ्चमशेषेण वल्लभेन स्वयंभुवः सागरौखनिभं भीमं दृष्ट्वा बाणार्दितं बलं मार्गते जाम्बवन्तं स्म हनुमान् स विभीषणः स्वभावजरयायुक्तं वृद्धं शतशरैश्चितं प्रजापतिसुतं वीरं शाम्यन्तमिव पावकं दृष्ट्वा तम् उपसङ्गम्य पौलस्त्यो वाक्यमब्रवीत् कच्चिदाद्या शरैस्तीक्ष्णैः प्राणानाध्वंसितास्तव विभीषणवच श्रुत्वा जाम्बवान् वृक्षपुङ्गवः कृच्छ्रादभ्युत्किरन्वाक्यं वचनमब्रवीत् नैऋतेन्द्रमहावीर्य स्वरेण त्वाभिलक्षये पीड्यमानः श्रुतैर्बाणैर्न त्वां पश्यामि चक्षुषा अञ्जनासुप्रजायेन मातरिश्वासनैर्रत हनुमान् वानरश्रेष्ठः प्राणान् धारयते क्वचित् श्रुत्वा जाम्बवतो वाक्यमवाचेदं विभीषणः आर्यपुत्रावतिक्रम्य कस्मात् पृच्छसि मारुतिं नैव राजनि सुग्रीवे नागन्धेनापि राघवे आर्यसन्दर्शितः स्नेहो यथा वायुसुते परः विभीषणवच श्रुत्वा जाम्बवान् वाक्यमब्रवीत् शृणु नैरतशार्दूल यस्मात् पृच्छामि मारुतिं तस्मिन् जीवति वीरे तु हतमप्यहतं बलं हनुमत्युज्झितप्राणे जीवन्तोऽपि वयं हताः धरते मारुतिस्ताता मारुतप्रतिमो यदि वैश्वानरसमो वीर्य जीविताशा ततो भवेत् ततो वृद्धमुपागम्य नियमेनाभ्यवादयत् गृह्य जाम्बवतः पादौ हनुमान् मारुतात्मजः श्रुत्वा हनुमतो वाक्यं तथापि व्यथितेन्द्रियः पुनर्जातमिवात्मानं मन्यते सृक्षपुङ्गवः ततो ब्रवीन्महातेजा हनुमन्तं स जाम्बवान् आगच्छ हरिशार्दूल वानरांस्त्रातुमर्हसि नान्यो विक्रमपर्याप्तस्त्वमेषां परमः सखा तत् पराक्रमकालोऽयं नान्यं पश्यामि कञ्चन ऋक्षवानरवीराणामनीकानि प्रहर्षय विशल्यौ कुरु चाप्येतौ साधितौ रामलक्ष्मणौ गत्वा परममध्वानमुपट्टिपरिसागरं हिमवन्तं नगश्रेष्ठं हनुमान् गन्तुमर्हसि ततः काञ्चनमत्युच्छमृषभं पर्वतोत्तमं कैलासशिखरं चापि द्राक्ष्यस्यरिनिषूदन तयोः शिखरयोर्मध्ये प्रदीप्तमतुलप्रभं सर्वौषधियुतं वीर द्रक्षस्योषधिपर्वतं तस्य शार्दूलवानरशार्दूल चतस्रो मूर्ध्नि सम्भवाः द्रक्षस्योषधयो दीप्ता दीपयन्तो दिशो दश मृतसञ्जीविनीं चैव विशल्यकरणीमपि सावर्ण्यकरणीं चैव सन्धानकरणीं तथा ताः सर्वा हनुमन् गृह्य क्षिप्रमागन्तुमर्हसि आश्वासय हरीन् प्राणैर्योज्य गन्धवहात्मजा श्रुत्वा जाम्बवतो वाक्यं हनुमान् हरिपुङ्गवः आपूर्यत बलोद्धर्षैरस्तोयवेगैरिवार्णवः स पर्वततटाग्रस्तः पीडयन् पर्वतोत्तमं हनुमान् दृश्यते वीरो द्वितीयपर्वतः हरिपादविनिर्भिन्नो निषसाद स सर्वतः न शशाक तदात्मानं सोढुं वृषनिपीडितः तस्य पेतुर्नगा भूमौ हरिवेगाच्छ जज्वलुः शृङ्गाणि च विशीर्यन्त पीडितस्य हनुमता तस्मिन् सम्पीड्यमाने तु भग्नद्रुमशिलातले न शेकुर्वानरास्थातुं घूर्णमानेन गोत्तमे सा घूर्णितमहाद्वारा प्रबध्नगृहगोपुरालङ्कात्रासा कुलारात्रो प्रणते वा भवत्तदा पृथ्वीधरसङ्काठो निपीड्य धरणीधरं पृथिवीं क्षोभयामास सार्णवा मारुतात्मजः
आरुरोह तदा तस्माद्धरेर्मलयपर्वतं मेरुमन्दरसङ्काशं नानाप्रस्रवणाकुलं नानाद्रुमलताकीर्णं मिकासिकमलोत्पलं सेवितं देवगन्धर्वैः षष्टियोजनमच्छ्रितं विद्याधरैर्मुनिगणैरप्सरोभिर्निषेवितं नानामृगगणाकीर्णं बहुकन्दरशोभितं सर्वानानुकलयंस्तत्र यक्षगन्धर्वकिन्नरान् हनुमान्मेघसङ्काशो ववृथे मारुतात्मजः पद्भ्यान्तु शैलमापीड्य बडबामुखवन्मुखं विवृतोऽग्र्यं ननादोच्छैस्त्रासयन्निव राक्षसान् तस्य नानद्यमानस्य श्रुत्वा निनदमद्भुतं लङ्कास्था राक्षसाः सर्वे न शैकुः स्पन्दितं भयात् नमस्कृत्वाथ रामाय मारुतिर्भीमविक्रमः राघवार्थे परङ्कर्म समीहितपरन्तपः स पुच्छमुद्यम्य भुजङ्गकल्पं विनम्य पृष्ठं श्रवणे निकुञ्च्य निवृत्य वक्त्रं बडबामुखाभमापुप्लवे व्योमनि चण्डवेगः स वृक्ष षण्डांस्तरसा जहार शैलान् शिलाः प्राकृतवानरांश्च बाहुर्वेगोद्धत सम्प्रणुन्नास्ते क्षीणवेगाः सलिले निपेतुः सतो प्रसार्योरगभोगकल्पौ भुजौ भुजङ्गारी निकाशवीर्यः जगाममेरुं नगराजमग्र्यं द्विजः प्रकर्षन्निव वायुसूनुः ससागरं घूर्णितमीचमालं तथा भृशं भ्रामित सर्वसत्त्वं समीक्षमाणः सहसा जगाम चक्रं यथा विष्णुकराग्रमुक्तं सपर्वतान् वृक्षगणान् सरांसि नदीस्तटाकानि पुरोत्तमानि स्फीताञ्जनातानपि सम्प्रवीक्ष्य जगाम वेगात् पितुल्यवेगः आदित्यपथमाश्रित्य जगाम सगतक्लमः हनुमान्स्त्वरितो वीरः पितृतुल्यपराक्रमः जावेन महता युक्तो मारुतिर्मारुतो यथा जगाम हर्षार्दूलो दिशः शब्देन पूरयन् स्मरन् जाम्बवतो वाक्यं मारुतिर्वान्तरं सः ददर्श सहसा चापि हिमवन्तं महाकपिः नानाप्रसरणोपेतं बहुकन्दरनिर्झरं श्वेताभ्रचयसङ्काशैः शिखरैश्चारुदर्शनैः शोभितं विविधैर्वृक्षैरगमत्पर्वतोत्तमम् सतं समासाद्य महानगेन्द्रमतिप्रवृद्धोत्तम हेमशृङ्गं ददर्श पुण्यानि महाश्रमाणि सुरश्रिसङ्घोत्तमसेवितानि सब्रह्मकोशं रजातलायां च शक्रालयं रुद्रशरप्रमोक्षं हयाननं ब्रह्मशिरश्च दीप्तं ददर्श वैवस्वतकिङ्करांश्च वज्रालयं वैश्रवणालयं च सूर्यप्रभं सूर्यनिबन्धनं च ब्रह्मासनं शङ्करकार्मुकं च ददर्शनाभिं च वसुन्धरायाः कैलासमग्र्यं हिमवच्छिलाञ्च ततर्षभं काञ्चनशैलमग्र्यं सन्दीप्तसर्वौषधिसम्प्रदीप्तं तदर्श सर्वौषधिपर्वतेन्द्रं सदं समीक्ष्य नलरश्मिदीप्तं विसिष्मये वासवदूतसूनुः आवृत्य तं चौषधिपर्वतेन्द्रं तत्रौषधीनां विजयं चकार सयोजनसहस्राणि समतीत्य महाकविः दिव्योषधिधरं शैलं व्यचलन् मारुतात्मजः महोषध्यस्ततः सर्वतस्मिन् पर्वतसत्तमे विघ्नायार्थिनमायान्तं ततो जग्मुरदर्शनं सता महात्मा हनुमानपश्यं चोखोपचकोपाश्च वृषन्ननाद अमृष्यमाणोऽग्निनिकाशचक्षुः महीधरेन्द्रं तमुवाच वाक्यं किमेतदेवं सुविनिश्चितन्ते यदाघ्रघेनासीकृतानुकम्पः पश्याद्यमद्बाहु बलाभिभूतो विशीर्णमात्मानमथो नगेन्द्रः सदस्य शृङ्गं सनगं सनागं सकाञ्चनं धातुसहस्रजुष्टं विकीर्णकूटज्वलिताग्रसानं प्रागृह्य वेगात् सहसोर्ममाथा सतं समुत्पाट्य खमुत्पपात वित्राचलोकान् ससुरासुरेन्द्रान् संस्तूयमानः खचरैरनेकैः जगाम वेगात् गरुडोऽग्रवेगः स भास्कराध्वानमनुप्रपन्नस्तं भास्कराभं शिखरं प्रगृह्य बभौ तथा भास्करसन्निकाशो रवेः समीपे प्रतिभास्कराभः सुतेन शैलेन भृशन्मरराजा शैलोपमो गन्धवात्मजस्तु सहस्रधारेण सपावकेन चक्रेण खे विष्णुरिवार्पितेन तं वानराः प्रेक्ष विनेदुरुच्चैः सतानपि प्रेक्ष्य मुदा ननाद तेषां समुद्भुष्टरवं निशम्य लङ्कालया भीमतरं विनेदुः ततो महात्मा निपपात तस्मिन् शैलोत्तमे वानरसैन्यमध्ये हर्युत्तमे वानरसैन्यमध्ये विभीषणं तत्र सस्वजे च तावभ्युभौ मानुषराजपुत्रौ तं गन्धमाघ्राय महोषधीनां बभूवतुस्तत्र तदा विशल्या उत्तस्तुरन्ये च हरिप्रवीराः सर्वे विशल्या विरुजः क्षणेन हरिप्रवीरा निहताश्च ये स्युः गन्धेन तासां प्रवरोषधीनां सुप्ता निशान्तेष्विव सम्प्रबुद्धाः यदा प्रभृति लङ्कायां युद्धन्ते कपिराक्षसाः तथा प्रभृति मानार्थामाग्नेया रावणस्य च ये हन्यन्ते रणे तत्र राक्षसाः कपिकुञ्चरैः हताहतास्तु क्षिप्यन्ते सर्व एव तु सागरे हरिगन्धर्वमहात्मजस्तु तमोषधीशैलमुदग्रवीर्यः निनाय वेगाद्धिवमन्तमेव पुनश्च रामेण समाजगाम इत्यार्षे श्रीमद्रामायणे वाल्मीकिआदिकाव्ये
चतुर्विंशतिसहस्रकायां संहितायां युद्धकाण्डे ओषधिपर्वतानयनं नाम चतुस्सप्ततितमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।